ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतम् अथ दशमोऽध्यायः। शौनक उवाच। हत्वा स्वरिक्तस्पृद आततायिनो युधिष्ठिरो धर्मभृदां वरिष्ठः सखानुजै प्रत्यवरुद्ध भोजनः कथं प्रवृत्तः किमकारशीतक्तः। सूत उवाच। वंशं कुरोर्वंशदवाग्निनिर्हृतं संरोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्य ईश्वरो युधिष्ठिरं प्रीतमना बभूवः। निशम्य भीष्मोक्तमथाच्युतोक्तं प्रवृत्तविज्ञानविधूतविभ्रमः शशासगामिद्र इवाजिताश्रयः परिद्युपान्तामनुजानुवर्तितः। कामं ववर्ष पर्जन्य सर्वगामधुकामहि सिसिक्षुस्म व्रजान् गावः पयोसोदस्वतीर्मुदा नद्यः समुद्रा गिरियः सवन पत्तिविरुधदः फलन्द्योषधयः सर्वाः कामं मन्मृत्यस्तस्य वै नाधयो व्याधयः क्लेशा दैवभूतात्महेतवः अजातशत्रावभवन् जन्तूनां राज्ञी कर्हिचित् उषित्वा हास्तिनपुरे मासान् कतिपयान् हरिः सुहृदां च विशोकाय स्वसुश्च प्रियकाम्ययाम् आमन्त्र्यच्चाभ्यनुज्ञातः परिज्वज्याभिवाद्यतम् आरुरोह कथं रथं कैश्चित् परिष्वक्त्योऽभिवादितः सुभद्रा द्रौपदी कुन्ती विराडतनया तथा गान्धारी धृतराष्ट्रश्च युयुत्सुर्गौतमो यमौ वृकोदरश्च धौम्यश्च स्त्रियो मत्स्यसुधादयः नः शेखिरे विमुह्यन्तो विरहं शाङ्गदन्वनः सत्सङ्गान्मुक्तदुःसङ्गो हातुं नोत्सहते बुधः कीर्त्यमानं यशो यस्य सकृदा कर्ण्यं रोदरोचनं तस्मिन्यस्तधियः पार्था सखेरन् विरहं कथं दर्शनस्पर्शसल्लाप शयनासन भोजनैः सर्वे ते निमिषैर्क्षैस्तमनुद्रुतचेतसः वीक्षन्त स्नेहसम्बन्ध विचेलुस्तत्र तत्रः नर्युन्ददुग्धलदाबाष्पपौं औत्कृत्युण्डा देवकी सुते निर्यात्यगारो नो भद्रमिति स्याद्बान्धवस्त्रियः मृदङ्गशङ्खभेरश्च वीणापणवगोमुखाः दुन्दुर्या नखखण्डाद्या नेदुर्धुन्दुभयस्तदा प्रासादशिखरारूढाः कुरुनार्यो दिदृक्षया ववृक्षु कुसुमैः कृष्णं प्रेम वृडात्मिकेक्षणः सीतातपत्रं जग्राह मुक्तादाम विभूषितं रत्नदण्डं गुडाकेशः प्रियप्रियतमस्यः उद्धवः साध्यकिश्चैव व्यजने परमाद्भुते विकीर्यमाणः कुसुमैः रेजे मधुपदिपथि अश्रूयन्ताशिषत्या तत्र तत्र द्विजेरिताः नानुरूपानुरूपाश्च निर्गुणस्य गुणात्मनः अन्योन्यमासीत् सञ्जल्प उत्तमश्लोकचेतसां कौरवेन्द्रपुरस्त्रीणां सर्वश्रुतिमनोहरः स वै किलायं पुरुषः पुरातनो य एव आसीद विशेष आत्मनि अग्रे गुणेभ्यो जगदात्मनीश्वरे निलीमितात्मनिशि सुप्तक्षिक्तिः स एक भूयो निज वीर्यचोदितां स्वजीवमायां प्रकृतिं सृक्षतीम् अनामरुप्तान्मनिरूपनामनि विधिस्तमानोऽनुससार शास्त्रकृत् स वा अयं यत्पदमत्र सूरयो जितेन्द्रिया निर्जितमातरिश्वनः पश्यन्ति भक्त्युत्कलितामलात्मनान्
अन्वेष सत्त्वं परिमाष्टुमर्हति स वा अयं सख्यनुगीतसत्कथो वेदेषु गुह्येषु च गुह्यवादिभिः य एक ईशो जगदात्मलीलया सृजत्यवत्यत्ति न तत्र सज्जते यदा ह्यधर्मेण तमोधियो नृपा जीवन्ति तत्रैष हि सत्त्वदः किल दत्ते भगं सत्यमृदं दयां यशो भवाय रूपाणि ददद्युगे युगे अहो अलं श्लाघ्यतमं यदोकुलम् अहो अलं पुण्यतमं मधोर्वनं यदेष पुंसां वृषभश्रियः पतिः स्वजन्मना चङ्क्रमणेन चाञ्चति अहो भदस्वरः सत्करी कुशलस्ति पुण्ययशस्करी भुवः पश्यन्ति नित्यं यदनुग्रहेशितं स्मितावलोकं स्वपतिं स्म यत्प्रजाः नूनं व्रतस्नानुहुतादिनेश्वर समर्चितो ह्यस्य गृहीतपाणिभिः पिबन्ति यासख्यधरामृतं मुहुः व्रजस्त्रियः सम्मुहुर्यदाशयाः या वीर्यशुल्केन कृता स्वयंवरे प्रमथ्य चैद्यप्रमुखान् हि सूक्ष्मिनः प्रद्युम्नसाम्बाम्बसुतादयो परा याश्चाकृता भौमवधे सहस्रशः एता परं स्त्रीत्वमपास्तस्पैशलं निरस्तशौचं वद साधु कुर्वते यासां गृहात् पुष्करलोचनपतिः न जात्वपैत्या हृदि स्पृशन् एवं विदा गदन्तीनां सगिरपुरयोषितां निरीक्षणेनाभिनन्दन् सस्मितेन ययौ हरिः अजातशत्रुप्रदनां गोपीठाय मधुद्विषः परेभ्य शङ्कितः स्नेहात् प्रायुक्तश्चतुरङ्गिणीम् अध दुरागतान् शौरिः कौरवान् विरहादुरान् संनिवर्त्य दृढं स्निग्धान् प्रायात् स्म नगरीं प्रियैः कुरुजागलपाञ्चालान् शूरसेनान् सयामुनान् ब्रह्मावर्तं कुरुक्षेत्रं मत्स्यान् सारस्वतानथ मरुद्धन्वमधिक्रम्य सौवीराभिरयोपरान् आनर्थान् भार्गवोपागात् श्रान्तवाहो मनाग्विभुः तत्र तत्र हरिप्रत्युद्यतार्हणः सायं भेजे दिशं पञ्चात् विष्टो गां गतस्तदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषोऽप्याख्यान श्रीकृष्णद्वारकागमनं नाम दशमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।